चत्वारिंशः सर्गः। हनुमद्गमनाभ्यनुज्ञानम्। श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः वाचात्महितं वाक्यं सीतासुरसुतोपमा। त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानर। अर्धसञ्जातसस्येव वृष्टिं प्राप्य वसुन्धरा। यथा तं पुरुषव्याघ्रं गात्रैः शोकाभिकर्षितैः संस्पृशेयं सकामाहं तथा कुरु दयां मयि। अभिज्ञानं च रामस्य दद्या हरिगणोत्तम। क्षिप्तामिशीकां काकस्य कोपादेकाक्षी शातनीं मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः। त्वया प्रणष्टे तिलके त्वं किल स्मर्तुमर्हसि। स वीर्यवान् कथं सीताम् कृतां समनो मन्यसे। वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः एष चूडामणिर्दिव्यो मया सुपरिरक्षितः। एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ। एष निर्यातितः श्रीमान् मया ते वारिसम्भवः। अतः परं न शक्ष्यामि जीवितुं शोकलालसा। तं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः राक्षसीनां सुघोराणां तत्कृते मर्शयाम्यहम्। धारयिष्यामि मासं तु जीवितं शत्रुसूदन। मासादूर्ध्वं न जीविष्ये त्वया हीना नृपात्मज। घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी। त्वां च श्रुत्वा विषज्जन्तं न जीवेयमहं क्षणम्। वैदेह्यवचनं श्रुत्वा करुणं साश्रुभाषितम् अतः ब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन ते शपे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालपरिशोचितुम् इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनि। तावुभौ पुरुषव्याघ्रौ राजपुत्रावनिन्दितौ त्वद्दर्शनकृतोत्साहो लङ्कां भस्मीकरिष्यतः। अत्वा तु समरे क्रूरं रावणं सबान्धवम् राघवौ त्वां विशालाक्षी स्वां पुरीं प्रापयिष्यतः। तत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य भूयस्त्वं दातुमर्हसि। सा ब्रवीदत्तमेवेति मयाभिज्ञानमुत्तमम् एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम्। श्रद्धेयं हनुमन्वाक्यं तव वीर भविष्यति। स तं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे। तमुत्पातकृतोत्साहम् अवेक्ष हरिपुङ्गवम् वर्धमानं महावेगमुवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमन् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वं ब्रूयाह्यनामयम्। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभत्सनं च ब्रूयासु रामस्य गतः समीपं शिवस्य ते अध्वास्तु हरिप्रवीर। स राजपुत्र्या प्रतिवेदितार्थः कवे कृतार्थः परिहृष्टचेताः तदल्पशेषं प्रसमीक्ष्य कार्यं दृशं युधीशीं मनसा जगाम। इति श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः।